जयत्यति बलो रामो लक्ष्मणस्य महाबलः राजा जयति सुग्रीवो राघवेणा विपालितः दाशोहं कोशलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान शत्रुसैन्यानां निहन्ता मारुतात्मजः। नमस्कारः अस्माकं अत्यन्तं प्रियाः वीक्षकाः, ओंकार दूरदर्शन केन्द्रस्य अस्माकं संस्कृतम् इति कार्यक्रमस्य एतत् श्रृंखलायां युष्माकं सर्वेषां मम संस्कृत प्रिय बांधवानां हार्दं स्वागतम् अभिव्यनज्मि अहं तावत् भवताम् एव आकाशनीलं गोविंदः। महतः संतोषस्य विषयोऽयं वर्तते यत् अद्य मम अतिथि रूपेण ओंकार दूरदर्शन केन्द्रे कश्चन संस्कृत व्याकरणस्य मूर्धन्यो विद्वान् उपस्थितो विद्यते। आम्, प्राध्यापक डॉक्टर पदवीकः विष्णुप्रसाद देवकोटा महाभागः मम अतिथित्वेन ओंकार दूरदर्शन केन्द्रे अधुना विराजते। असौ नेपाल संस्कृत विश्वविद्यालये व्याकरण शास्त्रस्य प्राध्यापनं करोति स्म। विद्यावारिधिकोऽयं आरंभकाले उपप्राध्यापक पर्यन्तं त्रिभुवन विश्वविद्यालये व्याकरण शास्त्रम् अध्यापयति स्म। अमुना नेपाल संस्कृत विश्वविद्यालयस्य परीक्षा नियंत्रकस्य दायित्वम् अपि कदाचित् बोढं वर्तते। एतावत् भूमिका रूपेण निगद्य मम अद्यतन संवादस्य अतिथेः प्राध्यापक डॉक्टर विष्णुप्रसाद देवकोटा महाशयस्य अहं सर्वादौ हार्दं स्वागतं करोमि। महोदय विष्णुप्रसाद देवकोटा महाभाग, ओंकार दूरदर्शन केन्द्रस्य अस्माकं संस्कृतम् इति कार्यक्रमे भवतः हृद्गतं स्वागतं व्याहरामि। धन्यवादाः। मंगलं भगवान विष्णुर्मंगलं गरुड़ध्वजः मंगलं पुंडरीकाक्षमंगलाय तनोहरिः। अत्र खलु ओंकार टेलीविजन कार्यक्रमे भवान माम आहूतवान इत्येतदर्थं भवन्तं अहम् आशीर्वचा सनाथे। अस्तु। एवं गुरुवर्य, भवान तावत् महेंद्र संस्कृत विश्वविद्यालये व्याकरणस्य बहुकालम् अध्यापनम् अकरोत्। एवम् अस्ति गुरु, प्रायः वैश्विक स्तरे एव भाषाविदः संस्कृत व्याकरणं प्रशंसन्ति। तद् व्याकरणं बहु उत्तमं वर्तते, वैज्ञानिकत्वं च तत्र सन्निहितम् अस्ति, बहु चमत्कृत करोति व्याकरणम् इति वदन्ति। विषयेस्मिन् कः विचारः भवतः? तत्र व्याकरणस्य किं वा वैशिष्ट्यं भवेत्? जनसामान्याः संस्कृतव्याकरणस्य लाभं कथं गृह्णीयुः? शोभनं, व्याकरणं खलु शब्दसाधुत्वविधायकं शास्त्रं वर्तते। व्याकरणेन खलु पदानि व्युत्पाद्यन्ते, इदं पदं शुद्धं वर्तते अस्य प्रयोगः कर्तव्य, इदं च पदम् अशुद्धं वर्तते अस्य प्रयोगः न कर्तव्यः इति निर्देशति। एतावता भाषायां तत्रापि संस्कृतभाषायां संस्कृतस्य महान् महत्त्वं वर्तते। एकेन विदुषा उक्तमपि वर्तते, भावनिघण्टौ निघण्टुना विना वैद्यो विद्वान् व्याकरणं विना अनभ्यासेन धानुष्कः त्रयोहास्यस्य पाजनं हास्यस्य भाजनं। तत्र खलु निघण्टु यः न वेत्ति स कविराजः वैद्यो वा उपयुक्तः, कविराजः उपयुक्तः वैद्यो वा भवितुं नार्हति। तथैव यः खलु सैनिकः अभ्यासं न करोति प्रशिक्षणं न गृह्णाति स लक्ष्यभेदे न समर्थो भवति। यथा तथैव व्याकरणशास्त्रं यः खलु न पठति संस्कृतस्य ग्रन्थस्य लापनप्रसङ्गे संस्कृताध्ययनप्रसङ्गे यः खलु व्याकरणं न पठति स विद्वान् भवितुं नार्हति। एतावता कथनेन इदं स्पष्टं भवति संस्कृतभाषायां संस्कृतभाषायाः ग्रन्थानाम् अध्ययने बोधने च व्याकरणशास्त्रस्य महान् महत्त्वं वर्तते। तत्र सिद्धान्तज्योतिषशास्त्रे सिद्धान्तशिरोमणिकारः कथयति व्याकरणं खलु वेदस्य मुखं वर्तते, अथ च सरस्वत्याः मुखमपि व्याकरणं वर्तते। यः कश्चन वेदस्य मुखरूपं व्याकरणं सरस्वत्याः सदनरूपं व्याकरणं वेत्ति स सर्वाणि शास्त्राणि वेत्ति।
अन्येषां विषयाणां शास्त्राणां बोधने व्याकरणस्य आवश्यकता वर्तते यथा तथैव संस्कृतलेखने व्याकरणस्य अत्यावश्यकता भवति। एतावता संस्कृतग्रन्थानां बोधने संस्कृतसम्बद्धग्रन्थानां बोधने संस्कृतलेखने च व्याकरणशास्त्रस्य आत्यन्तिकी उपयोगिता वर्तते इति अनया दृष्ट्या अस्माकं महेन्द्रसंस्कृतविश्वविद्यालये व्याकरणविभागः वर्तते तत्र खलु मया व्याकरणशास्त्रं नव्यव्याकरणशास्त्रं पाठितं तत्र सार्धचतुर्विंशति वर्षाणि तत्र मया अध्यापितानि। एतावता व्याकरणशास्त्रस्य उद्देश्यं व्याकरणशास्त्रस्य प्रयोजनं स्पष्टं भवेत् इति अहं जानामि। अस्तु गुरुवर्य, सममेव केचित् जनाः एवं ब्रुवन्ति संस्कृतव्याकरणस्य नियमजाटिल्यादेव नियमकारणात् एव सूत्रबद्धतया एव तत्र भाषायां प्रवाहिता नागता दैनन्दिनजीवनात् दूरीभूतं संस्कृतं संस्कृतभाषा ततः व्यवहारपथात् दूरीभूता इति केचन अस्मासु आक्षिपन्ति। भवान् कथं तेषां मतं खण्डयति अथवा समर्थयति? आक्षेपः अयं खलु नेपालीभाषादृष्ट्या समीचीनः भवेत् परन्तु संस्कृतभाषादृष्ट्या अयम् आक्षेपः न समीचीनः मम बुद्धौ प्रतिभाति। यतः यदि व्याकरणं न स्यात् यदि व्याकरणेन भाषा क्लिष्टा कारिता व्याकरणेन भाषायाः क्लिष्टत्वं सम्पादितम् अस्य व्याकरणस्य यदि उपेक्षा कृता स्यात् तर्हि अस्माकं पूर्वजैः अस्माकं महर्षिभिः रामायणं लिखितं महाभारतं लिखितं पञ्चसहस्रवर्षात् पूर्वमपि लिखितं लिखिता यस्यां भाषायां तद् ते ग्रन्थाः लिखिताः सन्ति सा इदानीमपि बुध्यते व्याकरणस्य सामर्थ्यादेव। यदि व्याकरणशास्त्रं न स्यात् पाणिनीयव्याकरणं न स्यात् अन्येपि अन्यान्यपि व्याकरणशास्त्राणि न स्युः तर्हि तदानीन्तनलिखितानि रामायणमहाभारतादीनि महाभारतादिग्रन्थाः इदानीं न बुद्धाः स्युः। एतावता अहं तु कथयामि यद्यपि पाणिनीयव्याकरणे जाटिल्यं भवेत् तत्र श्रमाधिक्यं भवेत् तथापि व्याकरणेन महान् उपकारः कृतो वर्तते। यतः अनेन व्याकरणेन एतद् व्याकरणमाध्यमेन वेदाः अपि आंशिकरूपेण बुध्यन्ते महाभारतं बुध्यते रामायणञ्च बुध्यते। यदि पाणिनीयं व्याकरणम् अथवा व्याकरणमात्रं यदि अपसारितं स्यात् अस्य उपेक्षा स्यात् तर्हि इदानीम् अस्माभिः रामायणमपि न बुध्येत महाभारतादिग्रन्थाश्च न बुद्धेरन्। एतावता अहं कथयामि व्याकरणस्य आवश्यकता इदानीमपि वर्तते भविष्यत्यपि भविष्यति पूर्वमपि आसीदेव। एवं तर्हि भवतः सुमहान् प्राध्यापनस्य अनुभवो विद्यते तत्र तावत् भवता बहवो बालाः पाठिताः एवं युवानश्च महता प्रमाणेन भवता पाठिताः व्याकरणशास्त्रे किमर्थम् अथ आहुस्वित् साकल्येन संस्कृतवाङ्मये एव तत्र विज्ञानां सुमहान् अभावो दृश्यते। एवं च महेन्द्रसंस्कृतविश्वविद्यानिलयात् इदानीं पठित्वा ये आगच्छन्ति प्रायः ते प्रमाणपत्रधराः एव तत्र पदवीमेव स्वीकुर्वन्ति न तु ज्ञानम् आसादयन्ति। कि कः हेतुर्भवेत् एतदर्थं भवान् किम्? अयमपि प्रश्नः शोभनः सामयिकस्य। मया बहवः छात्राः व्याकरणविषयः व्याकरणविषयं पाठिताः सन्ति ते खलु इदानीमपि अस्माकं विश्वविद्यालयस्य तत्तत् विद्यापीठेषु प्राध्यापयन्तः सन्ति। वाल्मीकिविद्यापीठे एव द्वित्राः छात्राः भीम कण्डेल नारायण पौडेल वर्तते अथ जनताविद्यापीठे केन्द्रीयविद्यापीठे च मम शिष्याः सन्ति हरिलाल पौडेल इत्यादयः। सर्वे विद्वांसः न भवन्ति यस्य कस्यापि विषये यस्मिन् कस्मिन्नपि विषये सर्वे विद्वांसः तद्विषये नैव भवन्ति एतत् सत्यं। परन्तु केचन व्याकरणविषयस्य इदानीन्तनाः धुरन्धराः शिष्याः सन्ति ते परिगणयितुं शक्यन्ते। अस्माकं विश्वविद्यालयस्य यानि खलु विद्यापीठानि सन्ति तेषु सर्वत्र तेषु सर्वेषु विद्यापीठेषु मम छात्राः
सन्तोषजनकरूपेण प्राध्यापयन्तः सन्ति एतावता अहं नाहं स्वीकरोमि ये खलु पठन्ति व्याकरणशास्त्रं संस्कृतं वा सर्वे ते अयोग्या एव भवन्ति इति नाहं स्वीकर्तुं शक्यन्ते सर्वेषु विषयेषु केचन विद्वांसः भवन्ति केचन मध्यमाः भवन्ति केचन अविद्वांसोऽपि भवन्ति एतत् सर्वम् अस्य संसारस्य वैशिष्ट्यं वर्तते एवं नाम विश्वविद्यानिलयस्यैव दोषो नास्ति संसारस्यैव इयं स्थितिः भवति सर्वे नैव जानन्ति इति महोदय गुरुवर्य अस्माभिः एकः प्रकल्पः इह आरब्धो वर्तते अहं प्रायः मम अतिथिन् प्रश्नमेकं करोमि केषाञ्चन ऊहा वर्तते संस्कृतं यदा कदापि प्राक्कालेपि पुरातनकालेपि संस्कृतं तत्र व्यवहारभाषा नासीत् शास्त्रभाषा एव आसीत् इति केचन न वदन्ति परन्तु निकटवर्तिनि भारतदेशे अपि च अन्यत्रापि संस्कृतं जनभाषारूपेण प्रयुज्यमानं दृश्यते इह च सन्ति केचन संस्कृतवक्तारः त संस्कृतं जनभाषारूपेण कदाचित् आसीत् भवितुम् अर्हति आहुष्वित् किं वक्ति भवान् संस्कृतजनभाषा पाणिनिसमये खलु वर्तते एव आसीदेव तत्र पाणिनीयानि सूत्राणि संस्कृतं भाषारूपेण पाणिनिः कथयति तत्र बहुत्र बहूनि सूत्राणि तत्र दृश्यन्ते इदानीमपि अस्ति अव अस्य कारणं तु अनिवार्यरूपेण खलु अत्र नेपालदेशे संस्कृतं न पाठ्यते साधारणेषु विद्यालयेषु संस्कृतं संस्कृतस्य संरक्षणं संस्कृतस्य रक्षणं न वर्तते एतावता नेपालस्य ये खलु जनाः सन्ति ते सर्वे माध्यमिककक्षापर्यन्तम् अपि व्याकरणं न पठन्ति एतावता ते संस्कृतव्यवहारं कर्तुं शक्नुवन्ति इति न कथयितुं शक्यते परन्तु ये खलु संस्कृतविश्वविद्यालये संस्कृतमाध्यमिकविद्यालयेषु पठन्ति ते संस्कृतं वदन्ति अव संस्कृतस्य व्यावहारिकत्वाय संस्कृतस्य अनिवार्यता विधेया इत्यपि अहं वक्तुम् इदानीं समर्थोऽस्मि सर्वेषां कृते निर्धारितम् एव व्याकरणशास्त्रं संस्कृतं न वर्तते तर्हि तत्र ते विज्ञा कथं भवेयुः एतावता पूर्वं संस्कृतं रक्षणीयं प्रवेशिकाकक्षापर्यन्तं तेषु तत्र पठित्वा ये खलु समागमिष्यन्ति केचन संस्कृतविश्वविद्यालये गमिष्यन्ति केचन अत्र त्रिभुवनविश्वविद्यालये अन्यत्र वा विश्वविद्यालये गमिष्यन्ति ये खलु संस्कृतविश्वविद्यालये गमिष्यन्ति ते संस्कृतस्य बोद्धारा एव गमिष्यन्ति एतावता जनभाषा संस्कृतस्य जनभाषात्वाभावे सर्वकारोऽपि कारणं वर्तते तत्रापि महेन्द्रसंस्कृतविश्वविद्यालयः यया येन रूपेण तेन कार्यं करणीयमासीत् तत् कार्यं न कृतं भवेत् तत्र राजनीतेः प्रभावः तत्र प्रभावः बहु दृश्यते तत्र न विद्वांसः एव पदाधिकारित्वेन तत्र गच्छन्ति संस्कृतं न जानानोपि तत्र पदाधिकारित्वेन गतवन्तः सन्ति ते संस्कृतम् अजानानैः पदाधिकारिभिः कथं न संस्कृतस्य अनुकूलता विधेया स्यात् इति अहं विचारयामि एवं महोदय तावत् सर्वकारीयं साहाय्यं कियता प्रमाणेन संस्कृतक्षेत्रेण लब्धं वर्तते लभ्यमानम् अस्ति भवता इदानीमेव प्रोक्तं तत्र संस्कृतविश्वविद्यानिलये संस्कृतज्ञो जनो नैव चीयते पदाधिकारीरूपेण नाम तत्र उच्चपदवीषु ये आरूढाः सन्ति ते संस्कृतं नैव विदन्ति तत्कारणात् इत्थं एवं भूतं जायमानम् अस्ति इति भवान् वदति तावत् भवता परीक्षानियन्त्रकस्य दायित्वमपि स्वीकृतं वर्तते भवतः अनुभवः कीदृक् अस्ति सर्वकारस्य दृष्टिः कीदृशी वर्तते संस्कृतक्षेत्रमादाय सर्वकारेण खलु वित्तं प्रत्तं वर्तते अस्माकं विश्वविद्यालयाय तेनैव अस्माभिः वेतनं भुज्यते निवृत्तिवेतनमपि भुज्यते सर्वकारेण किञ्चित् द्रव्यं प्रत्तम् अस्ति एतत्तु सत्यमेव परन्तु तस्य द्रव्यस्य समुचितेन उपयोगेन इदानीं पठनपाठनं शिथिलायितं दृश्यते तदनुसारं न दृश्यते
एतावता द्रव्याणि स्वल्पानि सन्ति इति तु सत्यं केचन कार्य काचन कार्यशाला कापि कार्यशाला गोष्ठी इदानीं तत्र विश्वविद्यालये न भवति द्रव्याभावात्। एतावता शिक्षकेषु विद्यार्थिषु च कथं योग्यता आयास्यति। द्रव्यस्य अभावस्तु विश्वविद्यालये वर्तते एव, देशे एव द्रव्यस्य अभावः वर्तते, तदन्तर्गते महेन्द्रसंस्कृतविश्वविद्यालये अपि वर्तते। स्वल्पस्य द्रव्यस्य विनियोगेन मुख्यानि कार्याणि भवन्ति, न कार्यशाला गोष्ठी आदि भवन्ति। एतावता जनानां योग्यता वृद्धिः कथं स्यात्? सर्वाणि सन्ति, अब अत्र स्वतन्त्रता वर्तते, परीक्षायामपि स्वतन्त्रता स्यात् इति विद्यार्थिनः इच्छन्ति, तत्तु न शोभनं। कक्षायाम् अहं गुरुत्वेन अहं कथयामि, कक्षायां गुरवः क्रूराः सन्तु, परीक्षाभवने कक्षायां क्रूराः न सन्तु, कक्षायां खलु गुरवः मृदवः भवन्तु। परीक्षा प्रकोष्ठे च ते क्रूराः भवन्तु, परीक्षणे च क्रूराः भवन्तु, यदि विश्वविद्यालयेपि तादृशान् जनान् समर्थयतु इति। एतादृशः विधिर्यदि भवति तदा सर्वेपि योग्याः भविष्यन्ति। सर्वत्र स्वतन्त्रता वर्तते, परीक्षायामपि स्वतन्त्रता, परीक्षणेपि स्वतन्त्रता, अन्यत्रापि स्वतन्त्रता यदि दीयते तर्हि योग्यतायाः शैथिल्यम् अवश्यमेव भवति। अहम् एतावता कथयामि, पाठने मृदवः, परीक्षणे परीक्षासञ्चालने च क्रूराः यदि वयं भविष्यामः तदेव संस्कृतस्य उन्नतिर्भविष्यति, गुणात्मिका उन्नतिर्भविष्यति, संख्यात्मिका तु संख्यात्मिकायै वृद्धये सर्वकारेण पर्याप्तं द्रव्यं देयं, तदनुसारेण सर्वेषाम् उच्चाव्यवस्था स्यात्, प्रशिक्षणं स्यात्, शिक्षकाणां प्रशिक्षणं स्यात्, विद्यार्थिनामपि प्रशिक्षणं स्यात्। यदा प्रशिक्षणं भवति तर्हि विषयस्य योग्यता वर्धते एव। एवं मम प्रिय संस्कृतबान्धवाः द्रष्टारः, अद्य अहं प्रतिदिन संस्कृतव्याकरणविदुषा प्राध्यापक डाक्टर विष्णुप्रसाद देवकोटा महाभागेन सह अस्माकं संस्कृतम् इति कार्यक्रमे संवादं कुर्वन् अस्मि। अस्तु, संवादं इतोपि अग्रे नयामि। महोदय, अस्माकं देशे संस्कृतस्य एवं तत्र गुरुकुलानाम् अपि सामीचीन्यं कथं भवेत्? यतोहि गुरुकुलानि उत्तमानि भवन्ति चेत् संस्कृतविश्वविद्यानिलये तेषां प्रवेशः सुकरो भवेत्। अतः आरम्भकालात् एव बालानां तत्र संस्कृते कश्चन संस्कारः भवेत्, तदर्थं भवतः तावान् बहुकालस्य अनुभवो विद्यते, अतः इदानीं गुरुकुलसञ्चालकान् भवान् किं निर्दिशति, किञ्च तत्र कीदृशम् अनुरोधं करोति तेभ्यः, कथं कारं ते गुरुकुलानि अथवा संस्कृतविद्यालयान् चालयेयुः इति? ये खलु महेन्द्रसंस्कृतविश्वविद्यालये नेपालसंस्कृतविश्वविद्यालये पदाधिकारिणः उपकुलपतिमहोदयाः अत्र नियुक्ता अभूवन्, तान् प्रायः सर्वान् अहम् अनुरोधं करोमि स्म पूर्वमपि, कि आश्रमतः आगताः छात्राः आश्रमतः अस्माकं विश्वविद्यालये पठनाय आगच्छन्ति, आश्रमतः आगता विद्वांसः ते पूर्वा विद्वांसः न छात्राः पूर्वाधारयोग्याः भवन्ति, पूर्वाधारयोग्यतावन्तः भवन्ति, अनुशासिताः भवन्ति। एतदर्थम् एतेषाम् अनुशासनेन एतेषां पूर्वाधारयोग्यतावत्त्वेन अस्माकं विश्वविद्यालयः शोभायमानो वर्तते। एतावता यदि विश्वविद्यालयः इच्छति योग्याः छात्राः आश्रमतः आगच्छेयुः, तदर्थं विश्वविद्यालयेन केचन शिक्षकाः तत्र प्रेषणीयाः इति अहं कथयामि स्म। पदाधिकारी यः खलु उपकुलपति तत्र गच्छन्ति, मम कार्यावधौ ये खलु मया अनुभूताः कुलपतयः, तेषां कृते मया अनुरोधः बहुत्र कृतः, तदाधारेण इदानीं तदाधारेण एव न कथयामि, तेषामपि इच्छा भवेत् तदाधारेण
ये देवघाट इशु महेश आश्रम वर्तते अन्योपि आश्रम वर्तते तत्र अस्माकं विश्वविद्यालयतः द्वित्राः शिक्षकाः तत्र प्रेषिताः सन्ति विश्वविद्यालय एव वेतनं तेषां कृते ददाति तत्र कार्यमेव ते कुर्वन्ति एतावता इदानीं पर्यन्तं खलु आश्रमाः शोभना सन्ति तेषां कार्यं शोभनं वर्तते सन्तोषजनकं वर्तते तस्य सन्तोष तस्याः सन्तोषजनकतायाः वृद्ध्यर्थं सर्वकारेण अथवा विश्वविद्यालयेन द्रव्याणां विनियोगेनापि तत्र आश्रमशिक्षायाः वर्धनं योग्यतावर्धनं कर्तव्यम् इति मम विश्वासः आश्रमतः ये खलु छात्राः तत्र पठितुं गच्छन्ति ते योग्याः भवन्ति अनुशासिताः भवन्ति तादृशा एव सर्वे नेपाल संस्कृत विश्वविद्यालयस्य पाठकाः छात्राः भवेयुः इति इच्छया मया तद् बहुत्र उक्तं तदनुसारेण अत्र व्यवस्था अपि भूता वर्तते अहं सन्तोषम् अनुभवामि तत् तस्य कार्यस्य कृते एवं गुरुवर्य तत्र तावत् व्याकरण विषयस्य भवान् महान् विद्वान् विद्यते इति कृत्वा व्याकरणसम्बद्धम् एव एकं प्रश्नं विदधामि तावत् व्याकरणशास्त्रस्य निर्मितिः चतुर्दश माहेश्वरसूत्रकारणात् तत्र अभूत् इति उच्यते एवञ्च ततः पूर्वमपि आपिशली इत्यादयः ऐन्द्रशाकटायन इत्यादयः वैयाकरणाः आसन् इति प्रोच्यते परन्तु यदि पाणिनेः व्याकरणम् अन्तरा अन्येषां व्याकरणग्रन्थाः इदानीम् उपलभ्यन्ते आहुष्वित् नैव सन्ति चेत् तेषां पाणिनेः पूर्ववर्तिनां वैयाकरणानां तैः प्रणीतग्रन्थानां च अध्ययनम् अध्यापनं वा कुतो जायमानं न दृश्यते किं वक्ति भवान् व्याकरणे खलु द्विधाः ग्रन्थाः भवन्ति एवं प्रक्रियाग्रन्थाः अर्थग्रन्थाश्च एवं पाणिनि अतिरिक्तेन विदुषा या पाणिन्यतिरिक्तैः विद्वद्भिः यत् खलु व्याकरणं पूर्वं लिखितं ते ग्रन्थाः प्रक्रियासम्बद्धा एव भवन्ति स्म पाणिनिव्याकरणस्य खलु एकः पक्षः प्रक्रिया वर्तते अपरः पक्षः सूत्रक्रमानुसारिता वर्तते अन्येषु व्याकरणेषु सूत्रक्रमानुसारिता अपि न दृश्यते तत्र वैदिकत्वम् अपि न दृश्यते अन्येषु व्याकरणेषु पाणिनीयातिरिक्तेषु अन्येषु व्याकरणेषु वैदिकशब्दानां विचारः न दृश्यते एतावता पाणिनीयव्याकरणस्य वैशिष्ट्यम् अपरञ्च पाणिनीय व्याकरणस्य वैशिष्ट्यकारणं किम् अभूत् एतत् अहं कथयामि शास्त्री आचार्यपर्यन्तं खलु लक्षणग्रन्थाः निर्धारिताः सन्ति तेषां बोधार्थं तेषां सम्यक्तया बोधार्थं सम्यक्तया पठनार्थं पाठनार्थं च तद्मूलकं पाणिनीयप्रक्रियाग्रन्थम् एव अस्माभिः पाणिनीयग्रन्थः एव अस्माभिः पाठ्यते एतावता अन्येपि वैयाकरणाः सन्ति कार्यं तेषां व्याकरणैरपि प्रक्रियायाः कार्यं चलति परन्तु उपरिष्टात् शास्त्रीकक्षायाम् आचार्यकक्षायाञ्च लक्षणग्रन्थानां तत् पठनाधारेण तत्र पाठनम् असम्भवं भवति एतावता प्रारम्भतः सिद्धान्तकौमुदीतः प्रौढमनोरमा शेखर इत्यादि ग्रन्थाः रक्षिताः सन्ति तेषां कारणात् अपि सिद्धान्तकौमुदी प्रौढमनोरमा शेखर इत्यादीनां व्यवस्थया अपि अन्येषां व्याकरणानां प्रायः विलुप्तिर् इदानीं दृश्यते नव्यव्याकरणस्य प्रभावः वाराणस्यामपि वर्तते अस्माकं विश्वविद्यालये अपि वर्तते तत्र वाराणस्यां वाराणसी संस्कृतविश्वविद्यालये नव्यव्याकरणं प्राच्यव्याकरणम् इति कृता व्याकरणद्वयं पाठ्यते अत्र केवलं नव्यव्याकरणमेव पाठ्यते नव्यव्याकरणे खलु सिद्धान्तकौमुदी प्रौढमनोरमा शेखरः पाठ्यते एतादृशपाठ्यक्रमस्य व्यवस्थया अपि अन्येषां व्याकरणानां लुप्तिर् अनुभूयते इदानीं प्रचारः प्रसारः इदानीं न दृश्यते अस्य वैज्ञानिकत्वं तु वर्तते एव अस्य पाणिनीयव्याकरणस्य वैज्ञानिकत्वं वर्तते एतावतापि
वैदेशिकैरपि एतत् पाणिनीयं व्याकरणं प्रशंसितं वर्तते तथा तत्र व्या न केवलं व्याकरणकर्तॄणामेव अपि तु तत्र काव्यसृष्टॄणाम् अपि काव्यकर्तॄणां तत्र कवीनाम् अपि तत्र जन्म इति वृत्तादि सन्दर्भेषु अस्माभिः कदाचित् मौनमेव आस्थेयं भवति कदाचित् तत्र उह बलात् स्वीकर्तव्यं भवति वैदेशिकाः एव अस्माकं कवीनां तत्र ग्रन्थकर्तॄणां तत्र विचारकाणां जन्मकालादिप्रसङ्गं ते निर्धारयन्ति चेत् तु कुतः न्यायः भवेत् अतः विषये एतस्मिन् विषये किमर्थं संस्कृतविद्वांसः मौनम् आचरन्ति आहुषित् वैदेशिकैः उक्तमेव विषयं पुरस्कुर्वन्ति कथम् इत्थम् अस्माभिः अनुभूयते संस्कृतविद्वांसां कृते भाषणं बहुभाषणं कुर्वन्ति संस्कृतविद्वांसः भाषणे प्रवीणा भवन्ति लेखने न प्रवीणा भवन्ति इति तु सत्यमेव तत्र लेखनीम् उच्चालयितुं न प्रयतन्ते एतत्तु सत्यमेव तथापि पूर्वं पाश्चात्यविद्वद्भिः लिखितं ग्रन्थकारस्य जीवनं ग्रन्थकारस्य परिचयः पूर्वं पठ्यते स्म अस्माभिरपि इदानीं तु अनेकैः विद्वांसः तत्र अनुसन्धानं कृतवन्तः सन्ति तत्र अनुसन्धानप्रसङ्गे वैयाकरणानां परिचयः दत्तो वर्तते अस्माकं विश्वविद्यालयस्य व्याकरणविषयस्य पाठ्यक्रमे आचार्यकक्षायां शास्त्रीयविषयस्य परिचयः शास्त्रकारस्य परिचयः इति शीर्षकम् अपि रक्षितं वर्तते एतावता तेषां शीर्षकाणां पूर्त्यर्थं न वैदेशिककथनादेव पूर्ति तत्र आगमिष्यति अत्र विद्वद्भिः यल्लिखितं वर्तते तस्यापि उपयोगो क्रियते पूर्वं वैदेशिकविद्वद्भिः लिखितं गृह्यते स्म इदानीं तु अत्रत्याः विद्वांसोऽपि सन्ति तैः ग्रन्थाः लिखिताः सन्ति तैः ग्रन्थैरपि शास्त्रकारस्य परिचयो भवति शास्त्रस्य परिचयो भवति विश्वविद्यालये न यः खलु पाठ्यक्रमः निर्धारितः तत्र एतत् सर्वं पठ्यते च एतावते पूर्वं भवता यत् कथितं पूर्वं तादृशी स्थितिः आसीत् इदानीं तस्याः स्थितेः स्वल्पायितत्वं वर्तते एतद् देशीयैः यल्लिखितं प्रामाणिकं लिखितं तेन तस्य उपयोगः क्रियते परीक्षा च उत्तीर्यते एवं वा हा गुरुवर्य तर्हि सुष्ठु साधुतया भवता यत् अद्य आगत्य इह भणितं तत्र उपप्राध्यापकादीनां नियुक्त तत्र चयनप्रसङ्गे भवान् बहुधा तैः स्मृतो भवेत् तत्र विषयविज्ञत्वेन भवान् यदा कदापि तत्र गच्छति अस्माभिः किम् अनुष्ठानं विधेयं भवेत् साकल्येन इतोपि महान् प्रभावः जनानां जनसाधारणेषु च भवेत् तथा साधारणेषु जनेषु अपि संस्कृतस्य प्रभावः भवेत् यतोहि अत्र पूजादिकं पाठादिकं तु सर्वे कुर्वन्ति हिन्दवः सन्ति आवश्यक सनातनपरम्परां रक्षितुम् इच्छन्ति अतः ये पाठं कुर्वन्ति तेषाम् अर्थबोधोऽपि भवेत् चेत् वरं तदर्थम् अस्माभिः कित्थम् अनुष्ठानं विधेयं भवेत् तत्र भवान् शोभना प्रश्नः विद्यापरिश्रमाधीना भवति एवं यः खलु परिश्रमं करोति स विद्वान् भवति यदि पितरो विद्वांसौ स्तः तस्य पुत्रः यदि श्रमं न करोति विद्वान् न भवति एवं यः खलु कृषकः वर्तते कस्यापि पिता न संस्कृतं जानाति न त पठितवान् वर्तते तस्य पुत्रः यदि श्रमं करिष्यति स पुत्रः विद्वान् भवितुम् अर्हति विद्वान् भवति एतावता विद्यायां कस्यामपि विद्यायां श्रमस्य आवश्यकता तु वर्तते एव इदानीं खलु कस्यापि विषयवस्तुनः ज्ञानार्थम् एकस्य ग्रन्थस्य पठने नैव कार्यं न चलति यथा सिद्धान्तकौमुद्यां समासग्रहणस्य प्रयोजनं सम्यक्तया ज्ञातुम् इष्यते तर्हि सिद्धान्तकौमुद्यां यल्लिखितं वर्तते तत्तु पठितव्यमेव तस्य टीकासु यल्लिखितं तत्तु पठितमेव प्रक्रियाकौमुदीकारेण रामचन्द्राचार्येण तद्विषये किं लिखितं तदपि पठनीयं
रूपावतार कारेण यल्लिखितं तदपि पठनीयं नैकं शास्त्रम अधियानो गच्छति शास्त्र निर्णयम् इति अस्माकं शास्त्राणां भणितिर्वर्तते एकं एकमेव शास्त्रं पठित्वा तद् विषये स विद्वान् भवितुं नार्हति तत्र विषये अनेके अनेकानि शास्त्राणि यः खलु पठति स विद्वान् भवितुम् अर्हति तस्मिन् विषये एतावता नैकं शास्त्रम् अधियानो गच्छति शास्त्रनिर्णयं पूर्वं तु श्रमः कर्तव्य तदनन्तरम् एकस्मिन् विषये अनेके ग्रन्थाः पठनीया तत्र जिज्ञासा रक्षणीया गुरवः भवन्ति ते सम्यक् बोधयिष्यन्ति इति एतत् सर्वं यदि क्रियते तर्हि कस्मिन्नपि विषये विद्वत्ता समागमिष्यति विश्वविद्यालये नापि यः खलु विद्वान् वर्तते यः खलु श्रमशीलः वर्तते तस्य कृते उदारता स्वीकरणीया तस्य कृते अवसरः देयः ये खलु अज्ञाः सन्ति राजनीतेः उपयोगेन तत्र पदभारं ग्रहीतुम् इच्छन्ति तेषां पराभवः यदि विश्वविद्यालयेन तत्रत्य अधिकारिभिः यदि तस्य भाव तस्याः भावनाया यदि निर्मूलं क्रियते तर्हि विषयगत दक्षतायाः वृद्धिः भविष्यति विषयगत दक्षतावन्तः वृद्धिं यस्यन्ति तदा देशोऽपि उन्नतः भविष्यति संस्कृतविश्वविद्यालयेऽपि उन्नतः भविष्यति एतावता श्रमस्य आवश्यकता ईशमानिताया ईमानदारी ईशमानितायाः आवश्यकत्वं बहुशास्त्रपठनम् अपि आवश्यकं भवति एतेः उपायाः यदि क्रियेरन् तर्हि सर्वोऽपि विद्वान् भवितुम् अर्हति अस्तु गुरुवर्य मम निमन्त्रणं पुरस्कृत्य भवान् पूर्वं यदा यस्मिन् अवधौ मया स्मृतः तदा काठ्मण्डुनगरात् बहिरासीत् अत्र आगत्य इदं प्राथम्येन भवान् मम वचः पुरस्कृतवान् तावत् दूरतः काठ्मण्डुनगरेपि किञ्चित् दूरे वास वर्तते अत्र अस्माकं दूरदर्शनकेन्द्रात् ततः आगत्य स्वकीयम् अमूल्यं समयम् एतावत् लालित्यपूर्णं व्याख्यानं च प्रदाय अस्मान् अनुगृहीतवान् अस्ति तदर्थं समयस्य कृते भवतः अनुग्रहाय च वयं तत्र प्रणामान् विधाय भवते नैकविधान् धन्यवादान् अर्पयामः अहमपि भवता कृतज्ञोऽस्मि ओंकार टेलिविजन् इत्यनेन अहमपि पुरस्कृतम् आत्मानम् अहं मन्ये मया यत् किमपि ज्ञातं त्रुटितभाषयापि मया अभिव्यक्तं सर्वमपि नाभिव्यक्तं यत्किञ्चित् मया अभिव्यक्तं तेन ओंकार टेलिविजनः भवान् गोविन्दश्च सन्तुष्यतु यदि अवसरः आगमिष्यति वयं वर्तामहे एव इति कथयित्वा विरमामि नूनमपि पश्चादपि भविष्यति न किञ्चित् बहु उत्तमं धन्यवादाः मम प्रियसंस्कृतवीक्षकाः भवतां सर्वेषां एषः कार्यक्रमः भवद्भिः कथम् अनुभूयमानः वर्तते एतत् सर्वमपि भवन्तः मञ्जुषापट्टिकासु लिखन्तु अनुवारं प्रतिवारम् एनं कार्यक्रमं स्वीकुर्वन्तु कार्यक्रमस्य प्रतिभागिता युष्माकम् अपि भवति अहं हरिष्यामि युष्माकम् एव सन्दर्शनबलात् एतावत् प्रोच्य अद्यतनकार्यक्रमात् विरन्तुम् इहे अहं तावत् आकाशनीलं गोविन्दः भवतां समेषां भूयात् तावत् सर्वविधमङ्गलं जयतु संस्कृतं जयतु नेपालदेशः धन्यवादः जयतु संस्कृतम्